வாய்ஸ் சரியா கேட்க மாட்டேங்குது. ஏதோ அட்ஜஸ்ட் பண்ணிருக்கீங்க நீங்க. இல்ல, உங்க நான் வாய்ஸ் செக் மட்டும். பண்ணேன். என் செட்டிங்ஸ் ஆக்சுவலி நான் செக் பண்ணேன். எனக்கு தெரியல, வால்யூம் ஃபுல்லா தான் இருக்கு. I'll have it checked tomorrow. Jai Shri Krishna sir, happy new year sir. Wish you the same. Jai Sri Krishna எல்லாருக்கும். ஹாப்பி நியூ இயர் ஆங்கில சார். நல் எல்லாருக்கும் ஆங்கில புத்தாண்டு நல்வாழ்த்துக்கள். Thank you, sir. Wish you the same, Jai sir. Sri Jai Shri Krishna. Jai Sri Krishna. रामचन्द्राय जनकराजजामनोहराय मामगाभीषदाय महितमङ्गलम् कोसलेशाय मन्दहासदासभूषणाय वासवादिविनुतसवरदमङ्गलम् चारुकुङ्कुमोभेदचन्दनादिचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिगाय जलदशतृषदेह चारुमङ्गलम् देवकीपुत्राय देवदेवोत्तमाय साबजादगुरुवराय भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्रवाननाय अण्डजातवाहनाय अदुलमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्रकामिताय शुभकमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुमुखचित्तकामिताय शुभकमङ्गलम् रामदासमृदुलहृदयतामरसनिवासाय स्वामि भद्रगिरिवराय सर्वमङ्गलम् रामदासमृदुलहृदयतामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम् स्वामि भद्रगिरिवराय सर्वमङ्गलम् स्वामि भद्रगिरिवराय दिव्यमङ्गलम् हरिकाक्षाय पूर्णचन्द्रवाननाय अण्डजातवाहनाय अदुलमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुजनचित्रकामिताय शुभकमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुमुखचित्तकामिताय शुभकमङ्गलम् रामदासमृदुलहृदयतामरसनिवासाय स्वामि भद्रगिरिवराय सर्वमङ्गलम् रामदासमृदुलहृदयतामरसनिवासाय स्वामि भद्रगिरिवराय दिव्यमङ्गलम्. அற்புதமா இருந்தது வாசுவிஜி, ரொம்ப நல்லா இருந்தது. Thank you sir. Very nice. சொல்லட்டுமா சார்? இந்த பாட்டு. சொல்லுங்க. இந்த பாட்டு அப்புறம் நீங்க குரூப்ல போஸ்ட் பண்ணுங்க ஜி. வாசுவிஜி. போடுறேன் போடுறேன். जय श्री कृष्ण। ஜெய் ஸ்ரீ கிருஷ்ணஜி. अथ दशमोऽध्यायः, विभूतियोगः, श्लोक नम्बर् 10. तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते. 20. अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च. जय श्री कृष्ण sir. Wonderful G, very nice. So நீங்க எல்லாம் சொன்ன மாதிரி இந்த பஜகோவிந்தம் தான் எடுக்கலான்னு இருக்கேன். தை பிறந்த உடனே உடம்பு சரியா இருக்கும், அப்போ எடுக்கலான்னு இருக்கேன். ஸோ எல்லாருக்கும் ஓகேன்னு தோணுச்சுன்னா அதே பண்ணலாம் அடுத்ததா. ஜெய் ஸ்ரீ கிருஷ்ணா. சார், நீங்க இன்னும் கொஞ்சம் ரெஸ்ட் எடுத்துக்க வேண்டாமா? இன்னும் என்ன ரெஸ்ட் எடுத்துக்கிறது? நான்லாம் ஆபீஸ் போகவே ஆரம்பிச்சாச்சு 2 நாளா. அப்படியா? ஆமா. ஆபீஸ் வேலைலாம் போகணும்னா பண்ணலாமா சாரோட சார்? மூஞ்சில ஒரு க்ளோ இருக்கு. இல்லாட்டா சோர்ந்து இருக்கிற மாதிரி இருக்கும். டிராவல்லாம் பண்ணலாமா சார்? டிராவல்லாம் கொஞ்சம் ரெஸ்ட்ரிக்ட் பண்ணுவேன். பட் ஆபீஸ் போறது என்ன, அரை மணி நேரம். வண்டி ஓட்டக்கூடாது அப்படின்னு சொல்லியிருக்கான், அவ்வளவுதான். மெயினா செல்ஃப் டிரைவிங் கிடையாது, அது மட்டும்தான் ரிஸ்க் நிறுத்தி. எடுக்காதீங்க. கொஞ்சம் ரெஸ்டா இருக்கலாம் இன்னும் கொஞ்சம் நீங்க. எல்லாம் இப்போ அவ்வளவுதான். ரெஸ்ட் எடுத்துட்டா நமக்கு உடம்புக்கு ஒத்துக்காது. ஓகே ஜி, ஜெய் ஸ்ரீ கிருஷ்ணா. சொல்லலாமா? ஆரம்பிக்கலாமா? யா. ஓகே. ஆ. ஓம் நமோ பகவதே வாசுதேவாய தன்வந்திரயே அமிர்தகலசஹஸ்தாய சர்வாமய त्रैलोक्यनाथाय நமः. ஓம் நமோ பகவதே வாசுதேவாய தன்வந்திரயே அமிர்தகலசஹஸ்தாய சர்வாமய விநாசாய त्रैलोक्यनाथाय धन्वन्तरि महाविष्णवे नमः. ஓம் நமோ नमो भगवते वासुदेवाय தேவாய கலசஹஸ்தாய लोकनाथाय नाथाय धन्वन्तरि மகாவிஷ்ணவே நமः. நமः. ஸோ நம்ம 16 இருக்கும். எல்லா ஒருத்தர் ஒருத்தர் எல்லாமே சொல்லிடலாமா தியான ஸ்லோகா கண்டினியூஸா? முடியும்னா சொல்லலாம். எப்படி, ஃபுல்லாவேயா? ஃபுல்லாவே வா. டைம் இருக்குமா ஒன்பது அதுக்கு? தானேம்மா இருக்கு. இருக்கும். ஒன்பது, நம்ம 9 ஸ்லோகா தானே இருக்கு. ஆமா, சொல்லிடலாம். சரி, ஓகே. மியூட் பண்ணிக்கிறீங்களா ப்ளீஸ்? சீக்வென்ஸ்ல இல்ல. புவனாஜி, மியூட் பண்ணிக்கங்க. ஓகே. அனுஜாஜி, ஸ்டார்ட் பண்றீங்களா? जय श्री कृष्ण। ॐ पार्थाय प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं। देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला। अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवै रणनदी कैवर्तः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कडन् नानाज्ञानककेसरं हरिकथा सम्बोधना बोधितम्। लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्त्वन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति ये योगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। Balaji ji. Yeah, Jai Shri Krishna, ma'am. Shri Krishna. Om Om पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनी मम्बध्वामनुसन्धामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णप्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय प्रीतामृतसुते नमः। सर्वोपनिषदो गावो धोक्ता गोपालनन्दनः पार्थो वत्सस्तुधीर्भोक्ता दुःखं गीतामृतं महत्। वसुदेवसुधं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयत्रजला कान्तारणीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवै रणनति कैवर्तकः केशवः। पाराशर्यवसः सरोजममलं गीतार्थगन्धोत्कटन् नानाज्ञानककेशरं हरिकथा सम्बोधनाबोधितं लोके सज्जनषट्पदैरहरः पेपीयमानं मुधा भूयात् भारतपङ्कज कलिमलभरद्वंशीनश्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामकाः। ध्यानावस्थितत्तत्कथेन मनसा पश्यन्ति ये योगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। जय श्री कृष्ण। புவனாஜி. புவனாஜி சொல்றலா? ஓம் ஓம் பார்த்தாய பிரதிபோதிதாம் பகவதா நாராயணேன ஸ்வயம் व्यासेन कृतितां पुराणमुनिनां मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी मम्बत्वामनुसन्धदामतामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय दवक्त्र पत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकभाणये ज्ञानमुद्राय कृष्णाय गीतामृततुहे नमः। सर्वोपनिषदो गावो दोक्ता गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुःखं दुग्धं गीतामृतं महत्। वसुदेवसुधं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतडा जयत्रदजला गान्धारनीलोद्बला शल्यक्रागवती कृपेण वहनी वहनी कर्णेन वेलाकुला। अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्धिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तदः केशव। पाराचर्यवसस्सरोजममलं गीतार्थगन्धोत्कटं नानाज्ञानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जन षट्पदैरकरहै पेबीयमानं मुदा भूयात् भारतपङ्कजं कलिमलप्रदवंसिनी न श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्दितुपदिव्यैः सदैवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगा। ध्यानावस्थितत्कदेन मनसा पश्यन्ति ये योगिनो यस्यानन्दन्न विदुः सुरसुरासुरगणा देवाय तस्मै नमः। यं यं ब्रह्मा वरुणेन्द्र रुद्रमरुद அவ்வளவுதானா? ஆமா, இது ஓகே. திருப்பியும் சொல்றேன். பானுஜி. ஜெய் ஸ்ரீ கிருஷ்ணாமா. ஜெய் ஸ்ரீ கிருஷ்ணா. ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन क्रदितां पुराणमुनिना मध्ये महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनी मम्बत्वामनुसन्ददामि सन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमय प्रतीपः। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतां मृदुतुहे नमः। सर्वोपनिषतो दोगावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुक्तं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला कान्तारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला। अश्वत्थामविकर्णघोरमखरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशव। पाराशर्यवचः सरोजममलं गीतार्थगन्धोद्घटन् नानाज्ञानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जनषट्पतैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिन श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपथक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थित तत्कतेन मनसा पश्यन्ति यै योगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। जय श्री कृष्ण। कामेश्वरी जी। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्बद्वामनुसन्दतामि भगवत् गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायत पत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोक्ता गोपालनन्दनः पार्थो वत्सत्सुधीर्भोक्ता। दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहणी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचः सरोजममलं गीतार्थ गन्धोत्कटन् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जनषट्पदैरहरः पेपीयमानं मुधा भूयाद्भारतपङ्कजं कलिमल प्रध्वंसिन श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपा तमहौ वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगा। ध्यानावस्थितदद्गतेन मनसा पश्यन्ति यै योगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। Jayaji. Jayaji சொல்றீங்களா? पार्थ जय श्री कृष्ण जी। पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन प्रतिग्रथितां पुराणमुनिनां मध्ये महाभारतम्। अद्वैताम् अमृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी अम्ब त्वामनुसन्ततामि भगवद्गीते भवद्वेषिणी। नमोऽस्तु ते व्यासविशालबुद्धे उल्लारविन्दायतपत्रनेत्रे येन द्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो कावो दोक्ता गोपालनन्दनः पार्थो वत्सस्फुतिर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोणदडाजयत्रजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्धिनी सोत्तीर्णा खलु पाण्डवै रणनदी कैवर्तः केशवः। पाराशर्यवचस्तरोजममलं गीतार्थगन्धोत्कटन् नानाज्ञानककेसरं हरिकदा सम्बोधनाबोधितं लोकसज्जनषट्पदैरहरहः पेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमल प्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपा तमहौ वन्दे परमानन्दमाधवम्। यब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्कपदक्रमोपनिषदैर् गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा. அவ்வளவுதான். ஓகே. இந்த 9. ஜெயஸ்ரீ ஜி. जय श्री कृष्णा सर. ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीमम्ब त्वामनु सन्दधामि भगवद्गीते भवद्वेषिणीम्. नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः. प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः. सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुतीर्भोक्ता दुग्धं गीतामृतं महत्. वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्. भीष्मद्रोणतटा जयत्रथ जला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोरमकरा दुर्योधनावर्तिनी. ஃபோர்த் லைன் தெரியலமா. ஸ்கிரீன்ல இருக்கே. எனக்கு மறைஞ்சிருக்கே. सोत्तीर्णा खलु पाण्डवैरण रणनधी कैवर्तः केशव पाराशर्यवचः सरोजममलं गीतार्थ गन्धोत्कटन् नानाख्यानककेसरं हरिकथा सम्बोधना बोधितं लोके सज्जन षट्पदैरहरः पेपीय मानं मुदा भूयाद्भारत पङ्कजं कलिमलप्रध्वंसि न श्रेयसे. मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्. यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः सङ्गपदग्रमोपनिषदैर् गायन्ति यं सामगाः. సారీ, నోటీస్ వందండి. ధ్యానావస్థిత తద్గతేన మనసా పశ్యంతి యై యోగినో యశాంతన్ న విదుసురాసురగణ దేవాయ తస్మై నమః. கலாஜி. దేవాయ తస్మై నమః. ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्. नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन द्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः. प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृततुहे नमः. सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्. वसुदेव सुतं देवं कंसचाणूरमर्दनं। देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणदडा जयत्र गजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोर मकरा दुर्योधनावर्धिनी सोतीरा खलु पाण्डवैरणनदी कैवर्तः केशव। पाराचर्यवच सरोजममलं गीतार्थगन्धोत्कडन् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूया भारत पङ्कज कलिमलप्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थितदुःखदेन मनसा पश्यन्ति यै योगिनो यस्यान्तन्न विदुःसुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। जय श्री कृष्ण। लक्ष्मी गोपाल जी। அவங்க த்ரோட் இன்ஃபெக்ஷன்னால மியூட்ல இருக்கேன் மெசேஜ் பண்ணிருக்காங்க. சரி, என்னால முடியலம்மா, சொல்ல முடியாது. த்ரோட் இன்ஃபெக்ஷன் ஆயிருக்கு ரொம்ப. ஓகே, நான் பார்க்கல, சாரி. சாரி. கவிதா ஜி। जय श्री कृष्णा जी। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमसाध्यायिनी मद्भक्त्वामनुसन्धामि भगवद्गीते भवद्वेषिणीं। नमोऽस्तु ते व्यासाय विशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतदा जयत्रत जला गान्धारनीलोत्पला शल्यग्राहवति कृपेण वहनि कर्णेन वेलाकुला अश्वत्थाम विकर्णघोरमकरा दुर्योधनावर्तिनी सोदीर्ण खलु पाण्डवै रणनदी कैवर्तः केशव। पाराशर्यवच सरोज ममलं गीतार्थहन्तोत्कटन् नानाज्ञानककेसरं हरिहदा सम्बोधनाबोधितं लोके सज्जन षट्पदैरहरह पेपीयमानमुदा भूयत् भारत पङ्कजङ्कलिमलप्रत्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्कुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मवरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति। पदक्रमोपनिस्तैर्कान्तियं सामहः यानावस्थितगतेन मनसा पश्यन्त्ययोगिनो यस्यान्तन्न विदुः देवाय तस्मै नमः। देवाय तस्मै नमः। जय श्री कृष्ण। वासवी जी। वार्ताय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन क्रथितां प्राणमुनिना मध्ये महाभारतम् अद्वैतां ऋतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ततामि भगवद्गीते भवद्वेषिणीं। नमोऽस्तु ते व्यासविशालबुद्धे उल्लारविन्दाय तवत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपक प्रपन्नपारिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदिके नमः। सर्वोपनिषदो कावो दोक्ता गोपालनन्दनः पार्थो वत्ससुधीर्भोक्ता दुग्धं गीतां हृदं महद् वसुदेवसुदं देवं कं च चानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। विश्वद्रोणतडादयत्रदजला गान्धारनीरोद्बला शल्यक्रागवती कृपेण वगनी कर्णेन वेलाकुला अश्वत्थामविकर्णकोरमकरा दुर्योधनावर्तिनी शोतीर्णा खलु पाण्डवै रणनदी कैवर्तः केशवः पाराचर्यवससरोजममलं गीतार्थहन्तोत्कटं नानाख्यानककेशरं हरिकदा सम्बोधनापोदितं लोके सज्जनषट्पदैरहरः बेपीयमानं मुदा भूयात् भारतपङ्कजं कलिमलः प्रध्वंसिने श्रेयसे मूकं करोति वाचालं पङ्गुं लङ्कयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणोत्रमर्दग स्तुन्वन्ति दिव्यैः स्तवैः वेदैशाङ्कपत्र मोपनिषदैः गायन्ति यं सामगाः ध्यानवस्थिततत्तेन मनसा पश्यन्ति यं योगिनं यस्यान्तं न विदुसूरा सुरसुरगणा தேவாய தஸ்மை நமக தேவாய தஸ்மை நமக. இந்த புக்ல 3 4 நம்பர் எல்லாம் இல்லை, அதனால கடகடன்னு படிச்சுட்டேன் என்கிட்ட இருக்கிற புக்ல. சாரிங்க. No problem. Thank you. Maithili ji. Shri Krishna. ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन कृतितां पुराणमुनिना मध्ये महाभारतम् अद्वैतानमृतवर्षिणी भगवती अष्टादशाध्यायिनी अम्ब त्वामनुसन्दतामि भगवद्गीते भगवद्वेषिणी। नमोऽस्तु देवास विशालपुन्दे पुल्लारविन्दाय पत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमय प्रदीमः प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोक्ता गोपालनन्दन पार्थो वत्ससुधीर् भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणधरा जयद्रथजला कान्दारनीलोत्पला श्रयग्राहवति कृपेण वहनि कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमहर दुर्योधनावर्धनि श्रोत्रीणागल पाण्डवैरनपति कैवर्तः केशव पाराशर्यवश सरोजममलं गीतान्तगन्धोत्कटन् नानाख्यानककेसरं हरिकदा सम्बोधनाबोधितं लोके सज्जन षट्पदैरहरह पेपीयमानं मुदा भूयात् भारत पङ्कजं कलिमलं प्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुलं लङ्कयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेत्रमृतः सुदिन्वन्ति दिव्यैस्तदवै वेदेशाङ्गपदक्रमोपनिषदै गायन्ति यं सामगा ध्यानावस्थितकदेन मनसा पश्यन्ति यं मोहिनो यस्यातं ननु विदुः सुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। जय श्री कृष्ण। जी जी। ஜி யார் கூப்பிட்டேன்? ராஜி ஜி। ஓகே, ஜெய் ஸ்ரீ கிருஷ்ணா। जय श्री कृष्ण। ஓம் பார்த்தாய பிரதிபோதிதாம் பகவதா நாராயணேன ஸ்வயம் व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी अम्बध्वामनसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु देव नमोऽस्तु देव्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्रे येन द्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय तोतवेत्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृततुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्ससुधीर भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयत्रथ जला कान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्दिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्गतः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोद्गडन् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितं लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलं प्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहौ वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितसतकदेन मनसा। पश्यन्ति योगिनो यस्यान्दन्न विदुः सुरासुरगणा देवाय तस्मै नमः। सुभाषिनी जी। देवाय तस्मै नमः। जय श्री कृष्ण। जय श्री कृष्ण। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन क्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी अम्ब त्वामनुसन्ततामि भगवद्गीते भवद्वेषिणी। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दाय विन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृततुहे नमः। सर्वोपनिषदो गावो दोक्ता गोपालनन्दनः पार्थो वत्ससुधीर्भोक्ता दुक्तं गीतामृतं महत्। वसुदेवसुदं देवं कंसशानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतडा जयत्रदजला गान्धार नीलोत्पला शल्यग्रहा ग्रहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थाम विकर्ण घोर मकरा दुर्योधनावर्धिनी सोत्तीर्णा खलु पाण्डवैरणनति कैवर्तक केशव। पाराशर्यवचः सरोजममलं गीतार्थकन्दोत्कटं नानाज्ञानककेशरं हरिकथा सम्बोधना बोधितं लोके सज्जन षट्पदैरहरह पेपीयमानं मुधा भूयात् भारत पङ्कजं कलिमल भरद्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्र रुद्रमरुदः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं शामगा। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यै योगिनो यस्यान्तन् न विदुः देवाय तस्मै नमः। देवाय तस्मै नमः। जय श्री कृष्ण। श्यामला जी। जय श्री कृष्ण जी। जय श्री कृष्ण। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेय स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दतां सन्दधामि भगवद्गीते भवद्वेषिणीं। नमोऽस्तु देव्यासविशालबुद्धे पुल्लारविन्दायदपत्रनेत्र येनैत्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोक्ता गोपालनन्दनः। पार्थो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला कान्तारणीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला। अश्वत्थामा विकर्णकोरमकरा दुर्योधनावर्तिनी सोतीर्णा खलु पाण्डवैरणनति कैवर्तक केशवः। पाराशर्यवशसरोजममलं गीतार्थगङ्गोत्कडन् नानाज्ञानक केशरं हरिकथा सम्बोधना बोधितम्। लोके षड्जन षट्पदैरहरह पेपीयमानं मुदा भूयाद् भारत पङ्कजं करिमल प्रध्वंसिनः श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैः गायन्त्यं सामगाः। ध्यानावस्थितत्कथेन मनसा पश्यन्त्यं योगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। जय श्री कृष्ण। சுபஸ்ரீ ஜி. ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम्। अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्द यतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनि कर्णेन वेलाकुला। अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरननदी कैवर्तकः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटन् नानाज्ञानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपथक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति ययोगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। நான் சொல்றேன். ஜெய் ஸ்ரீ கிருஷ்ணா. ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीमष्टादशाध्यायिनी मम्बत्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णप्रज्वालितो ज्ञानमयप्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला। अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवर्तकः केशवः। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटन् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम्। लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसि न श्रेयसे। मूकं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तन्न विदुः सुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। देवाय तस्मै नमः। Very nice. Jai Shri Krishna. Beautiful.